अथ श्री व्यासकृतां पितृस्तोत्रां जाबालिरुवाच। गुरुन्वद महाभाग वेदव्यास जगद्गुरु गुरूणान्तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामह श्वशुरो मातुलश्चैव तथा मातामह स्मृतः। पितुर्ज्येष्ठा कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता। पत्न्यः पितामहादीनां तथैव गुरवः स्मृता। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता। पिता यस्य क्वचित् दृष्टो न तस्य कस्यचित् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित्। करोति सर्वदेवेषां पितरां चानुतप्ययः। अनुतापः पितुस्तीव्रां विषां दहति यं स्तुतां। जपादि विफलं तत्र दग्धशिप्त्युक्तबीजवत्। पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सस्तुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यत्नातुः पितरं यस्तु कियत् पुण्यस्य कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोति संशयम्। शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं शतं। ब्रह्मोवाच ॐ नमः पितृजन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः। सदा सुतोषाय शिवरूपाय ते नमः। सदा परागशमने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितां। नानापकर्म कृत्वापि यः स्तौति पितरं स्तुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। ॐ श्री पितृचरणार्पणमस्तु। जाबालिरुवाच गुरुन्वद महाभाग वेदव्यास जगद्गुरु गुरूणान्तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामह श्वशुरो मातुलश्चैव
तथा मातामहः स्मृतः। पितुर्ज्येष्ठा कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता। पत्न्यः पितामहादीनां तथैव गुरवः स्मृता। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता। पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रिया विधिः। वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित्। करोति सर्वदेवेषां पितरां चानुतप्ययः। अनुतापः पितुस्तीव्रां विषां दहति यं स्तुतां। जपादि विफलं तत्र दग्धशिप्त्युक्तबीजवत्। पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सस्तुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यत्नातुः पितरं यस्तु कियत् पुण्यस्य कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयाम्। शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं शतं। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदा सुतोषाय शिवरूपाय ते नमः सदा परादशमणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपो होम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितां नानापकर्म कृत्वापि यः स्तौति पितरं स्तुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति ॐ श्री पितृचरणार्पणमस्तु जाबालिरुवाच गुरुन्वद महाभाग वेदव्यास जगद्गुरु गुरूणान्तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठा कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः
पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचिद्गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेषां पितरां चानुतप्ययः अनुतापः पितुस्तीव्रां विषां दहति यं स्तुतां जपादि विफलं तत्र दग्धशिप्त्युक्तबीजवत् पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सस्तुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यत्नातुः पितरं यस्तु कियत् पुण्यस्य कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयाम् शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं शतं ब्रह्मोवाच ॐ नमः पितृजन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदा सुतोषाय शिवरूपाय ते नमः सदा परागशमने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपो होम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितां नानापकर्म कृत्वापि यः स्तौति पितरं स्तुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति ॐ श्री पितृचरणार्पणमस्तु जाबालिरुवाच गुरुन्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचिद्गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेषां पितरां चानुतप्ययः अनुतापः पितुस्तीव्रां
विषां दहति यं स्तुताम् जपादि विफलं तत्र दग्धशिप्त्युक्तबीजवत् पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सस्तुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यत्नातुः पितरं यस्तु कियत् पुण्यस्य कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयाम् शृणु वक्ष्ये पितुः स्तोत्रम् विष्णवे ब्रह्मणोदितम् नाभिपद्मोद्भवो येन तुष्टाव पितरं शतम् ब्रह्मोवाच ॐ नमः पितृजन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदा सुतोषाय शिवरूपाय ते नमः सदा परादशमणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितां नानापकर्म कृत्वापि यः स्तौति पितरं स्तुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति ॐ श्री पितृचरणार्पणमस्तु जाबालिरुवाच गुरुन्वद महाभाग वेदव्यास जगद्गुरु गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेषां पितरां चानुतप्ययः अनुतापः पितुस्तीव्रां विषां दहति यं स्तुताम् जपादि विफलं तत्र दग्धशिप्त्युक्तबीजवत् पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सस्तुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यत्नातुः पितरं यस्तु कियत् पुण्यस्य कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयाम्
शृणुवक्षे पितुः स्तोत्रम् विष्णवे ब्रह्मणोदितम् नाभिपद्मोद्भवो येन तुष्टाव पितरं शतम् ब्रह्मोवाच ॐ नमः पितृजन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदा सुतोषाय शिवरूपाय ते नमः सदा परागशमने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरो च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितां नानापकर्म कृत्वापि यः स्तौति पितरं स्तुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति ॐ श्री पितृचरणार्पणमस्तु जाबालिरुवाच गुरुन्वद महाभाग वेदव्यास जगद्गुरु गुरूणान्तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामह श्वशुरो मातुलश्चैव तथा मातामह स्मृतः पितुर्ज्येष्ठा कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यश क्वचित् दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेषां पितरां चानुतप्ययः अनुतापः पितुस्तीव्रं विषां दहति यं स्तुतां जपादि विफलं तत्र दग्धशिप्त्युक्तबीजवत् पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सस्तुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यत्नातुः पितरं यस्तु कियत् पुण्यस्य कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयाम् शृणु वक्षे पितुः स्तोत्रम् विष्णवे ब्रह्मणोदितम् नाभिपद्मोद्भवो येन तुष्टाव पितरं शतम् ब्रह्मोवाच ॐ नमः पितृजन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने
सर्वतीर्थावलोकाय करुणासागराय च नमः सदा सुतोषाय शिवरूपाय ते नमः सदा परादशमणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितां नानापकर्म कृत्वापि यः स्तौति पितरं स्तुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। ॐ श्री पितृचरणार्पणमस्तु। जाबालिरुवाच गुरुन्वद महाभाग वेदव्यास जगद्गुरु गुरूणां च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामह श्वशुरो मातुलश्चैव तथा मातामह स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यश क्वचिद्दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेषां पितरां चानुतप्ययः अनुतापः पितुस्तीव्रां विषां दहति यं स्तुतां जपादि विफलं तत्र दग्धशिप्त्युक्तबीजवत् पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सस्तुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यत्नातुः पितरं यस्तु कियत् पुण्यस्य कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयाम् शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं शतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदा सुतोषाय शिवरूपाय ते नमः सदा परादशमणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम
जपादि यस्य दर्शनम् महागुरुश गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यम् तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितां नानापकर्म कृत्वापि यः स्तौति पितरं स्तुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। ॐ श्री पितृचरणार्पणमस्तु। जाबालिरुवाच गुरुन्वद महाभाग वेदव्यास जगद्गुरु गुरूणान्तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यश क्वचित् दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेषां पितरां चानुतप्ययः अनुतापः पितुस्तीव्रां विषां दहति यं स्तुतां जपादि विफलं तत्र दग्धशिप्त्युक्तबीजवत् पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सस्तुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यत्नातुः पितरं यस्तु कियत् पुण्यस्य कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयम् शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं शतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदा सुतोषाय शिवरूपाय ते नमः सदा परादशमणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरुश गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च
स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितां नानापकर्म कृत्वापि यः स्तौति पितरं स्तुतः स ध्रुवं प्रविधायैव प्रायश्चित्तां सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। ॐ श्री पितृचरणार्पणमस्तु। जाबालिरुवाच गुरुन्वद महाभाग वेदव्यास जगद्गुरु गुरूणां च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः ज्येष्ठभ्राता पितामह श्वशुरो मातुलश्चैव तथा मातामह स्मृतः। पितुर्ज्येष्ठा कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता। पत्न्यः पितामहादीनां तथैव गुरवः स्मृता। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता। पिता यश क्वचिद्दृष्टो न तस्य कस्यचित् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित्। करोति सर्वदेवेषां पितरां चानुतप्ययः। अनुतापः पितुस्तीव्रां विषां दहति यं स्तुतां। जपादिविफलं तत्र दग्धशिप्त्युक्तबीजवत्। पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सस्तुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यत्नातुः पितरं यस्तु कियत् पुण्यस्य कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोति संशयाम्। शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं शतं। ब्रह्मोवाच ॐ नमः पितृजन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः। सदा सुतोषाय शिवरूपाय ते नमः। सदा परादशमणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपो होम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितां नानापकर्म कृत्वापि यः स्तौति पितरं स्तुतः स ध्रुवं प्रविधायैव प्रायश्चित्तां सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति।
ॐ श्री पितृचरणार्पणमस्तु। जाबालिरुवाच गुरुन्वद महाभाग वेदव्यास जगद्गुरु गुरूणान्तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता। पत्न्यः पितामहादीनां तथैव गुरवः स्मृता। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता। पिता यस्य क्वचित् दृष्टो न तस्य कस्यचित् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित्। करोति सर्वदेवेषां पितरां चानुतप्ययः। अनुतापः पितुस्तीव्रां विषां दहति यं स्तुतां। जपादि विफलं तत्र दग्धशिप्त्युक्तबीजवत्। पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सस्तुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यत्नातुः पितरं यस्तु कियत् पुण्यस्य कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोति संशयाम्। शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं शतं। ब्रह्मोवाच ॐ नमः पितृजन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः। सदा सुतोषाय शिवरूपाय ते नमः। सदा परादशमणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितां। नानापकर्म कृत्वापि यः स्तौति पितरं स्तुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। ॐ श्री पितृचरणार्पणमस्तु।